एकादशस्कन्धः अथ सप्तदशोऽध्यायः। रागं वृन्दावनसारङ्ग। उद्धव उवाच यस्त्वया विहितः पूर्वं धर्मस्त्वद्भक्तिलक्षणः वर्णाश्रमाचारवतां सर्वेषां द्विपदामपि यथानुष्ठीयमानेन त्वयि भक्तिर्नृणां भवेत् स्वधर्मेण अरविन्दाक्ष तत्समाख्यातुमर्हसि पुरा किल महाबाहो धर्मं परमकं प्रभो यत्तेन हंसरूपेण ब्राह्मणेभ्यातमाधव स इदानीं सुमहता कालेनामित्रकर्षण न प्रायो भवितामर्त्यलोके प्रागनुशासितः वक्ता कर्ता वितानान्यो धर्मस्य अच्युतते भुवि सभायामपि वैरिञ्च्यां यत्र मूर्तिधरा कलाः कर्त्रा वित्रा प्रवक्त्रा च भवता मधुसूदन त्यक्ते महीतले देव विनष्टं कः प्रवक्ष्यते तत्त्वं न सर्वधर्मज्ञ धर्मः तद्भक्तिरक्षणः यथा यस्य विधीयेत श्रीशुक उवाच तं स्वमुख्येन पृष्टस्य भगवान् हरिः प्रीतक्षेमाय मर्त्यानां धर्मानाः सनातनान् श्रीभगवानुवाच धर्म्य एव तव प्रश्नो श्रेयसकरो नृणां वर्णाश्रमाचारवतां तम् उद्धव निबोध मे आदौ कृतयुगे वर्णो नृणां हंस इति स्मृतः कृत्याः प्रजा जात्या तस्मात् कृतयुगं विदुः वेदः प्रणवेवाग्रे धर्मोऽहं विषरूपदृक् उपासते तपोनिष्ठां सम्मा मुक्तकिल्बिषः त्रेतामुखे महाभाग प्राणान् मे हृदयात्रये विद्या प्रादुरभूतस्याहमासं त्रिवृण्मकः विप्रक्षत्रियविच्छूद्रा मुखबाहुरुपादग्राः वैराजात् पुरुषात् जाताय आत्माचारलक्षणाः गृहाश्रमो जगनतो ब्रह्मचर्यं हृदो मम पक्षस्थानाद्वने वासः न्यासशीर्षनि संस्थितः वर्णानाम् आश्रमाणां च जन्मभूमि अनुसारिणीः आसन् प्रकृतयो नृणां नीचैः नीचोत्तमोत्तमाः क्षमोदमस्तपः शौचं सन्तोषक्षान्तिरार्जवम् मद्भक्तिश्च दया सत्यं ब्रह्म प्रकृतयस्मिमाः तेजोबलं धृतिशौर्यं तितिक्षौदार्यमुद्यमः धैर्यं ब्रह्मण्यतैश्वर्यं क्षत्रः प्रकृतयस्मिमाः आस्तिक्यं दाननिष्ठा च दम्भो ब्रह्मसेवनम् अतुरिष्टहार्थोपचगैः वैश्यः प्रकृतयस्मिमाः शुश्रूषणं द्विजगवां देवानां शाप्यमायया तत्र लब्धेन सन्तोषः शूद्रः प्रकृतयस्मिमाः असौचं अनृतं स्तेयं नास्तिक्यं शुष्कविग्रहाय कामक्रोधश्च सर्षश्च स्वभावो अन्ते वसायिना अहिंसा सत्यमस्तेयं कामक्रोधलोभता भूतप्रिय इतेहा च धर्मोऽयं सार्ववर्णिकः द्वितीयं प्राप्यानुपूर्वात् जन्मोपनयनं द्विजः वसन् गुरुकुले दान्तो ब्रह्मादीत चाहुतः मेखलाजिनदण्डाक्ष ब्रह्मसूत्रकमण्डलून् जटिलः अदौत तद्वासः रक्तः पीतकुशान् ददत् स्नानभोजन होमेषु जपोचारे च वाग्यतः न च ध्यान करोमानि कक्षोपस्थगतान्यपि रेतो नावकिरेज्जातो ब्रह्मव्रतधर स्वयम् अवकीर्णे वगाह्याप्सु यथा सुः त्रिपदीं जपेत् अग्नियर्काचार्य गोविप्र गुरुवृद्धसुरान् शुचिः समाहित उपासीत सन्ध्ये च यदवाग्जपन् आचार्यं मां विजानीयात् नावमन्येत कर्हिचित् न मर्त्य बुद्ध्या सूयेत सर्वदेवमयो गुरुः सायं प्रातरुपानीय भक्ष्यं तस्मै निवेदयेत् यच्छान्यन्यदपि अनुज्ञातम् उपयुञ्जीत संयतः शुश्रूषमान आचार्यं सदोपासीत नीचवत् यानशय्यासनस्थानैः नातिदूरे कृताञ्जलिः
एवं वृतो गुरुकुले वसेद् भोगविवर्जितः विद्या समाप्यते यावत् बिभ्रद्व्रतमखण्डितम् यद्यसौ छन्दसां लोकम् आरोक्ष्यन् ब्रह्मविष्टपम् गुरवे विन्यसे देहम् स्वाध्यायार्थम् बृहत्व्रतः अग्नौ गुरौ आत्मनि च सर्वभूतेषु मां परम् अपृथग्धीरुपासीत ब्रह्मवर्चस्वी अकल्मषः प्रीणामिरीक्षणस्पर्शसंलापश्वेलनादिकम् प्राणिनः विसुनीभूतान् अग्रतः त्यजेत् शौचमाचमनं स्नानं सन्ध्या उपासनमार्जवम् दीप्तसेवा जपो स्पृश्या भक्ष्या सम्भाष्यवर्जनम् सर्वाश्रमप्रयुक्तोऽयं यमः कुलनन्दन मद्भावः सर्वभूतेषु मनोक्वाक्काय संयमः एवं बृहत्व्रतधरो ब्राह्मणः अग्निरिवज्ज्वलन् मद्भक्तिस्तीव्रतपस्नादग्धकर्माशयो मलः अतानन्तरमावेक्ष्यन् यथा जिज्ञासितागमः गुरवे दक्षिणां दत्त्वा स्नायात् गुरु अनुमोदितः गृहं वनं वोपविशेत् प्रव्रजेत् द्विजोत्तमः आश्रमादाश्रमं गच्छेत् न अन्यतावत् परश्चरेत् गृहार्थी सदृशीं भार्याम् उद्वहेद जुगुप्सितां यवीयसीं तु वयसा तां सवर्णाम् अनुक्रमात् इज्याद्ये दानानि सर्वेषां द्विजन्मनाम् प्रतिग्रहोद्यापनं च ब्राह्मणस्यैव याजनम् प्रतिग्रहं मन्यमानः तपस्तेजो यशोनुदम् अन्याभ्यामेव जीवेत शिलैर्वा दोषदृक्तयोः ब्राह्मणस्य हि देहोऽयं क्षुद्रकामाय नेष्यते कृच्छ्राय तपसे च इह प्रेत्यानन्तसुखाय च शिलोञ्च वृत्त्या परितुष्टचित्तो धर्मं महान्तं विरजञ्जुषानः मयि अर्पितात्मा गृह एव तिष्ठत् नापि प्रसक्तः समुपैति शान्तिम् समुद्धरन्ति ये विप्रं सीदन्तं मत्परायणम् तानुद्धरिष्ये न चिरात् आपद्भ्यो नौरिवार्णवात् सर्वा समुद्धरेत् राजा पितेव व्यसनात् प्रजाः आत्मानम् आत्मना धीरः यथा गजपतिर्गजान् एवं विदो नरपतिः विमानेनार्कवर्चसा विदूयेह शुभं कृत्स्नम् इन्द्रेण सकमोदते सीदन् विप्रो वणिक्वृत्त्या पण्यैरैवापदं तरेत् खड्गेन वा पदाक्रान्तः नश्ववृत्त्या कथञ्चन वैश्यवृत्त्या तु राजन्यो जीवे मृगययापदि शरेद्वा विप्ररूपेण नश्ववृत्त्या कथञ्चन शूद्रवृत्तिं भजेद् वैश्यः शूद्रकारुकतक्रिया कृष्णामुक्तो न गर्ह्येन वृत्तिं लिप्सेत कर्मणा वेदाध्यायस्वधा स्वाहा मल्यन्नाध्येयथोदयम् देवर्षि पितृभूतानि मद्रूपाणि अन्वहं यजेत् यदृच्छयोपपन्नेन शुक्लेन उपार्जितेन वा धनेनापीडयन् नृत्यान् न्यायेनैवाहरेत् क्रतून् कुटुम्बेषु न सज्जेत न प्रमाद्येत् कुटुम्ब्यपि विपश्चिन्नश्वरं पश्येत् अदृष्टम् अपि दृष्टवत् पुत्रदाराप्तबन्धूनां सङ्गमपान्तसङ्गमः अनुदेहं वियन्त्येते स्वप्नो निद्रानुगो यथा इत्थं परिमृशन् मुक्तो गृहेषु अतिथिवद्वसन् न गृहैः अनुबध्येत निर्ममो निरहङ्कृतः कर्मभिः गृहमेदीयैः इष्ट्वा मामेव भक्तिमान् इष्टेत्वनं वा उपविशेत् प्रजावान् वा परिव्रजेत् यस्त्वासक्तमदीर्घेः पुत्रवित्तेशनातुरः त्रैणः कृपणधीर्मूढः अमाहम् इति बध्यते अहो मे पितरौ वृद्धौ भार्या बालात्मजाः अनाथा मामृते दीनाः कथं जीवन्ति दुःखिताः एवं गृहाशया क्षिप्तहृदयो मूढधीरयम् अतृप्तस्तान् अनुध्यायन्
मृतोन्धं विशते तमः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे सप्तदशोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।